ओम श्री बृहस्पति अष्टोत्तर शतनाम स्तोत्रम प्रारंभः। गुरुर्गुणवरो गोप्ता गोचरो गोपति प्रियः गुणे गुणवतां श्रेष्ठो गुरूणां गुरुरव्ययः जयता जयन्तो जयदो जीवो नन्तो जयावहः आंगीरसोद्भरासक्तो विविक्तोद्भरकृत्परः वाचस्पतिर्वसीवस्यो वरिष्ठो वाग्विचक्षणः चित्तशुद्धिकर श्रीमान् चैत्रश्चित्रशिखण्डिजः बृहद्रथो बृहद्भानुर्बृहस्पतिरभीष्टदः सुराचार्यः सुराराध्यः सुरकार्यहितं करः गीर्वाणपोषको धन्यो गीष्पतिर्गिरिशो नगः धीवरोधिषणो दिव्यभूषणो देवपूजितः धनुर्धरो दैत्यहन्ता दयासारो दयाकरः दारिद्र्यनाशको धन्यो दक्षिणायन संभवः धनुर्मेनाधिपो देवो धनुर्बाणधरो हरिः आंगीरसाब्ज संजातः आंगीरसकुलोद्भवः सिन्धुदेशाधिपो धीमान् स्वर्णवर्णश्चतुर्भुजः हेमांगदो हेमवपुर्हेमभूषणभूषितः पुष्यनाथः पुष्यरागमणिमण्डलमण्डितः काशपुष्पसमानाभः कलिदोषनिवारकः इन्द्रादिदेवो देवेशो देवताभीष्टदायकः असमानबलः सत्त्वगुणसम्पद्विभासुरः भूसुराभीष्टदो भूरि यशः पुण्यविवर्धनः धर्मरूपो धनाध्यक्षो धनथो धर्मपालनः सर्ववेदार्थतत्त्वज्ञः सर्वापद्विनिवारकः सर्वपापप्रशमनः स्वमतानुगतामरः ऋग्वेदपारगो रुक्षराशिमार्गप्रचारकः सदानन्दः सत्यसन्धः सत्यसङ्कल्पमानसः सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः ब्रह्मपुत्रो ब्राह्मणेशो ब्रह्मविद्याविशारदः समानाधिकनिर्मुक्तः सर्वलोकवसंवदः ससुरासुरगन्धर्ववन्दितः सत्यभाषणः नमः सुरेन्द्रवन्द्याय देवाचार्याय ते नमः नमस्तेऽनन्तसामर्थ्य वेदसिद्धान्तपारगः सदानंद नमस्तेस्तु नमः पीडाहराय च नमो वाचस्पते तुभ्यं नमस्ते पीतवाससे नमो द्वितीय रूपाय लंबकूर्चाय ते नमः नमः प्रहृष्टनेत्राय विप्राणां पतये नमः। इति श्री बृहस्पति अष्टोत्तर शतनाम स्तोत्रं संपूर्णम्। अधिकपाठः। नमो भार्गव शिष्याय विपन्नहितकारिणे नमस्ते सुरसैन्यानां विपत्तित्राणहेतवे बृहस्पतिः आचार्यो दयावान् सुफलक्षणः लोकत्रय गुरु श्रीमान् सर्वगः सर्वतो विभुः सर्वेशः सर्वधातुष्टः सर्वदः सर्वपूजितः अक्रोधनो मुनिश्रेष्ठो नीतिकर्ता जगत्पिता विश्वात्मा विश्वकर्ता च विश्वयोनिरयोनिजः भूर्भुवो धनदाता च भर्ता जीवो महाबलः बृहस्पतिः काश्यपेयो दयावान् सुफलक्षणः अभीष्टफलदः श्रीमान् शुभग्रह नमोस्तु ते बृहस्पतिस्सुराचार्यो देवासुरसुपूजितः आचार्यो दानवारिश्च सुरमन्त्री पुरोहितः कालज्ञः कालऋग्वेत्ता चित्तगश्च प्रजापतिः विष्णुकृष्णः सदा सूक्ष्म प्रतिदेवोज्ज्वलग्रहः